ठीक है यही तो थे यार। त्वमेव सर्वं मम देव देव जनेन शीतलीकरणं पुष्पैः देवताभिवन्दनं हस्ताभ्यामात्मवन्दनम् आरातिक्रियाकरणम् हस्तप्रक्षालनं मन्त्रपुष्पाञ्जलिः ॐ जनेन जन्मय जन्त देवास्तानि धर्माणि प्रथम न्यासन्नादेहनागं महिमा तदन्तर्ज पूर्वे साध्याः सन्ति देवाः गणजन जय जय करुणाब्धे श्री महादेव शंभो तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् अनेन यथा ज्ञानेन यथा लब्धोपचारैः पूजन पूर्वक पंचामृत अभिषेक कर्मणाख्येन तेन श्री काशी विश्वेश्वर धाम सदाशिवादिदेवताः सांगाः सपरिवाराः सायुधाः सशक्तिकाः सवाहनाः सकलाः प्रीयन्तां नमः मंत्राघातफला सन्तो प्रला सन्तु मनोरथाः शत्रूणां बुद्धिनाशोऽस्तु मित्राणां हृदयस्तव नमः पार्वतीपतये हर